विद्वान् प्रतिबद्धनस्तः तमेवं विद्वानमृतैः भवति नान्यप्रसादयनाय विद्यते स्वाहा यज्ञेन यज्ञमयदन्तदेवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्तदन्ते यत्र पूर्वे सास्यासन्ति देवाः स्वाहा हिरण्यवर्णाभ्रीं सुवर्णरजतस्रजां चन्द्राभ्यर्मयीं लक्ष्मीं जातवेदो महावः स्वाहा तां महावः जातवेदो लक्ष्मीर्मनपगामिनीः यस्याभिरण्यं विद्ये लिङ्गामश्वं पुरुषाणहं स्वाहा अश्वपूर्वामृतमध्यामस्तिनादत्तभोगिनी पक्वये श्रीर्मादेवी तुलनां स्वाहा सोऽस्मिनामिरण्यप्राकारामाद्रां ज्वलन्ति पद्मे स्थितां पक्ववर्णां तामिहो पक्वये श्रियं स्वाहा चन्द्रां प्रभासान्यददां ज्वलन्ति श्रीर्लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्तेनस्य तां त्वां वृणे स्वाहा आदित्यवर्णे तपसो विधातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाग्या लक्ष्मी स्वाहा उपयतु मां देव सगत्कीर्तिश्च मया सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे स्वाहा शक्तिपासामलाञ्जेषामलक्ष्मीर्नाशयाम्यहम् अभूतिमदवृत्तिं च सर्वान्निर्मुदमे ग्रहाः स्वाहा ईश्वरी गुणर्वभूतानां तामिहो पक्वये श्रियं स्वाहा सत्यमजीवने स्वाहा कर्दमेन प्रजा भूता भयनं भवकर्तमान् श्रियं वासय मे कुले मातरं पक्वमानिः स्वाहा सिद्धानि जिज्ञेशवधमेन्द्रे इन्द्रदेवीं मातरश्वश्रियं वासय मे कुले स्वाहा आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मभागिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो महावः स्वाहा आर्द्रां यष्करिणीं यक्षिं सुवर्णामेव भागिनीं सूर्यामिरणमयीं लक्ष्मीं जातवेदो महावः स्वाहा तां महावः जातवेदो लक्ष्मीर्मनवगामिनीं यस्यामिरण्यं प्रभो गङ्गावो दास्योऽश्वान् निन्देयं पुरुषाणां स्वाहा पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधराय साक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं सन्निधत्स्व स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् स्वाहा।